गणपतये नमः। ఓం నమః శివాయ. శ్రీరామ పట్టాభిషేకఘట్టః. తతః స ప్రయతో వృద్ధో వసిష్ఠో బ్రాహ్మణైः సహ రామం రత్నమయే పీఠే సహ సీతం న్యవేశయత్. వసిష్ఠో వామదేవశ్చ జాబాలి రథ కాశ్యపః कात्यायन सुयज्ञश्च गौतमो विजयस्तथा. अभ्यषिञ्च नरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा. ऋत्विग्भिः ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तदा योधैश्चैवाभ्यषिञ्चंस्ते सम्प्रहृष्टा सनैगमैः. सर्वौषधिरसैर्दिव्यैर्देवतैर्नभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः. ब्रह्मणा निर्मितं पूर्वं किरीटं रत्नशोभितम् अभिषिक्तः पुरायेन मनुस्तं दीप्ततेजसम्. तस्यान्ववाये राजानः क्रमाद्येनाभिषेचिताः सभायां हेमक्लुप्तायां शोभितायां महाजनैः रत्नैर्नानाविधैश्चैव चित्रितायां सुशोभनैः. नानारत्नमये पीठे कल्पयित्वा यथाविधि किरीटेन ततः पश्चाद्वसिष्ठेन महात्मना ऋत्विग्भिर्भूषणैश्चैव समयोक्षत राघवः. छत्रं तु तस्य जग्राह शत्रुघ्नः पाण्डुरं शुभं श्वेतं च बालव्यजनं सुग्रीवो वानरेश्वरः. ओं नमः शिवाय.